सहस्राशीर्षास्पुरुषः सहस्राक्षः सहस्रपात् स भूमिज्ञो सर्वतस्क्रतुवाद्या तिष्ठदशाङ्गुलम् पुरुष एवेदज्ञो सर्वं यत् भूतं यच्च भाव्यम् उतामृततु वशेषानो यदन्नेन तिरोहादे एतावानस्यामा हेमातोऽध्याया दुश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवे त्रिपादोर्ध उदयेत् पुरुषः पादो स्वेह भवत् पुनः तातो विश्वं वक्रामश्चासनानः सने अभे ततो विराडो जायता विराजो अधिपुरुषः शाजातो अत्यारिच्याता पश्चात् भूमिमतो पुरः तस्मादज्ञाचर्बाहुतः संवृतं वृषदाज्यम् पशुगुस्तागुश्चक्रे वायव्यानारण्या ग्राम्याश्च ये तस्मादज्ञाचर्बाहुतारोचः सामा निजज्ञिरे छन्दाग्नोषे जज्ञिरे तस्माद्याजस्तस्मादजायत तस्मादश्वा अजायन्ता एकेचो भयादातः गावो जज्ञिरे तस्मास्तस्माज्जाता अजावयाः तं यज्ञं बर्हिषि प्रोक्ष्यन् पुरुषं जातमग्रतः तेन देवा अयाजन्त साध्यारोषायश्च ये यत्पुरुषं व्याधादुःखाते दाव्याकल्पयन् मोघं केमस्यासेक्तं बाहो केमोरुपादा उच्ये।